ओम नमस्कार। अधिकरणद्वयमिदम् अत्यन्तं लघु वर्तते किल भवद्भिः निर्दिष्टम् अधिकरणद्वयम् अतीव लघु वर्तते। एवं द्वितीयाध्याये चतुर्थपादे अस्ति। पश्यामः यदि कदाचित् इतोपि एकम् अधिकरणं वक्तुम् अवकाशः भवेत्। बहुत आचार्य, यदि यदि शक्यते उपदेष्टुं शक्यते भवद्भिः। पश्यामः पश्यामः पश्यामः। श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। द्वितीयाध्याये चतुर्थे पादे चतुर्थमिदमधिकरणं तृतीयमिदमधिकरणं प्राण अणुत्वाधिकरणमिति आदौ मया निरूपणीयमस्ति। एकमेव सूत्रम् अणवश्च इति। अत्र प्राणशब्दः यद्यपि प्रयुक्तः परन्तु प्राणशब्देन इन्द्रियाणि उच्यन्ते। प्रायेण वेदान्तेषु यदा बहुवचनान्तः प्राणशब्दः श्रूयते तत्र इन्द्रियम् इत्यर्थे बहुधा बहुलं प्रयोगं पश्यामः। अत्रापि प्राणशब्देन इन्द्रियाणि उच्यन्ते। इदञ्च अधिकरणं किमर्थम् आरभ्यते इत्युक्ते इन्द्रियाणां परिच्छिन्नत्वं निर्णेतुम् इदमधिकरणम् आरभ्यते इति वक्तुं शक्नुमः। यावच्छक्ति अहं सरलया भाषया वदामि। इन्द्रियाणां परिच्छिन्नत्वं निरूपयितुम् इदम् अधिकरणम् आरभ्यते इति। किमर्थं तर्हि इन्द्रियाणां परिच्छिन्नत्वं विशिष्य निरूपणीयम् इति शङ्का भवति। यतोहि वयं यावत् जानीमः लोकतः सामान्यशास्त्रपर्यालोचनया अपि कथं जानीमः इत्युक्ते इन्द्रियाणि शरीरस्य अन्तः कार्यं कुर्वन्ति। चक्षुरादीनि इन्द्रियाणि अस्माकं ज्ञानोत्पत्त्यर्थं करणानि भवन्ति। चक्षुषा पश्यामः, श्रोत्रेन्द्रियेण शृणुमः इत्येवं। तर्हि ज्ञानं प्रति साधनत्वेन स्थितानाम् एतेषाम् इन्द्रियाणां स्थितिः कुत्र इत्युक्ते अस्माकं शरीरस्य अन्तः एव इन्द्रियाणि तिष्ठन्ति। शरीरञ्च एतावदेव वर्तते इति स्थिते तस्य अन्तः विद्यमानानि इन्द्रियाणि परिच्छिन्नानि वा अपरिच्छिन्नानि वा इति शङ्का भवति वा सामान्यतः इत्युक्ते न भवति इति भाति। यतः शरीरमेव परिच्छिन्नं, तस्य अन्तः विद्यमानानि इन्द्रियाणि अपरिच्छिन्नानि तु न भवन्ति। अपरिच्छिन्नम् इत्युक्ते सर्वत्र व्याप्य तिष्ठति इति। सर्वव्यापकम् इत्यर्थे अपरिच्छिन्नम् इति शब्दः। इदानीम् इन्द्रियाणां विषये यदा वयं चिन्तयामः तर्हि इन्द्रियाणि परिच्छिन्नस्य अस्य शरीरस्य अन्तः विद्यमानानि भवन्ति। तर्हि अवश्यं परिच्छिन्नान्येव भवन्ति। कथम् अपरिच्छिन्नत्वशङ्का। एवञ्च इन्द्रियं परिच्छिन्नं वा अपरिच्छिन्नं वा इति शङ्कायाम् इन्द्रियाणि परिच्छिन्नान्येव इति निर्णेतुम् इदम् अधिकरणम् आरभ्यते इत्युक्ते व्यर्थं किल अयं व्यर्थः खलु अयं विचारः शङ्का कर्तव्या। तदानीम् एवम् उच्यते यद्यपि सामान्यशास्त्रपर्यालोचनया वा श्रुतिपर्यालोचनया वा शङ्का न भवति, परन्तु साङ्ख्यशास्त्रम् इति एकं शास्त्रं वर्तते, तत्पर्यालोचनया पुनः शङ्का भवत्येव इति। ते खलु इन्द्रियाणाम् अपरिच्छिन्नत्वं निरूपयन्ति। साङ्ख्यमते इन्द्रियाणि अपरिच्छिन्नानि विभुरूपाणि भवन्ति, सर्वव्यापकानि इन्द्रियाणि तैः स्वीक्रियन्ते इति वर्तते। न केवलं स्वीक्रियन्ते, तत्र काञ्चन युक्तिमपि प्रदर्शयन्ति ते। तेषां रीत्या तथा वर्तते। तेषां रीत्या तत्र प्रकृतेर्महान्, ततो अहङ्कारः, अहङ्कारात् पञ्चतन्मात्राणि, एकादश इन्द्रियाणि इत्येवं सृष्टिक्रमः वर्तते।
तर्हि अहङ्कारात् उत्पन्नानि इन्द्रियाणि यदा भवन्ति तर्हि अहङ्कारस्य यः स्वभावः स एव स्वभावः इन्द्रियाणामपि भवति। अहङ्कारः इत्ययं पदार्थः परिच्छिन्नो न इति प्रथमतः निर्णीतम्। तत्र मूलप्रकृतिः अपरिच्छिन्ना, तस्य कार्यं साक्षात् कार्यं महत्तत्वं तदपि अपरिच्छिन्नं, तस्य महत्तत्वस्य कार्यम् अहङ्कारतत्त्वं तदपि अपरिच्छिन्नम्। अहङ्कारतत्त्वस्य कार्याणि भवन्ति इन्द्रियाणि, एकादश इन्द्रियाणि इति स्थिते अहङ्कारकार्यत्वादेव अहङ्काराणाम् अपरिच्छिन्नत्वात् तत् कार्यभूतानाम् इन्द्रियाणामपि अपरिच्छिन्नत्वमेव वक्तव्यम् इति साङ्ख्यानां मतं वर्तते। तर्हि कथम् अस्माकम् अनुभवविरोधः परिच्छिन्ने शरीरे अपरिच्छिन्नानि इन्द्रियाणि कथं तिष्ठन्ति कथं तिष्ठन्ति इति कार्यं कुर्वन्ति इति एका शङ्का जायते किल। तत्र ते वदेयुः एवं शङ्का न कर्तव्या, यतः परिच्छिन्ने शरीरे आत्मा तिष्ठति किल। आत्मा तिष्ठति इत्युक्ते आत्मा परिच्छिन्ने शरीरे अभिव्यक्तः वर्तते। यद्यपि आत्मा अपरिच्छिन्नः, शरीरं परिच्छिन्नमिति कृत्वा परिच्छिन्ने शरीरे आत्मा वर्तते इति व्यवहारः यथा योजनीयः तद्वदेव इदमपि योजनीयम् इति साङ्ख्यानां मतमस्ति। एवञ्च आत्मा यद्यपि विभुः आचार्य तेषां तत्र इदानीम् अस्माभिः उच्यते खलु क्वचित् आत्ममनस्संयोगो वा इन्द्रियमनसोः संयोगो वा सर्वदा भवति चेत् सर्वदा ज्ञानोत्पत्तिर्भवेत्, परन्तु तथा नास्ति इत्यत्र मनसः इन्द्रियाणां च संयोगः सर्वदा नास्ति, यतः अणुत्वात् इतः नाम नाडीं प्रविशति इत्यादि अस्माभिः उच्यते तर्कशास्त्रे। एवमेव यदि एतैः आत्मनः अपरिच्छिन्नत्वम् एवमेव इन्द्रियाणां च अपरिच्छिन्नत्वम् अङ्गीक्रियते, तर्हि तेषां विषये एतादृशप्रश्नेषु कथं उत्तरं भवति आचार्य? साङ्ख्यमते वा? साङ्ख्यमते कथम् उत्तरं भवति? साङ्ख्यमते इन्द्रियाणामपि अपरिच्छिन्नत्वं, यद्यपि स्वरूपेण ते अपरिच्छिन्नाः, तानि अपरिच्छिन्नानि इन्द्रियाणि, तथापि तेषां तत्र कार्यजननाय किञ्चित् तत्र अनेके नियमाः भवन्ति किल। यद्यपि आत्मा इदानीं विभुः, पश्यतु, आत्मनः विभुत्वेपि आत्मनि सर्वदा ज्ञानं न जायते भवदुक्तरीत्या इन्द्रियाणां सम्बन्धम् आदाय नियमः क्रियते। भवतां प्रश्नः कः? इन्द्रियाणामपि यदि विभुत्वं स्यात् तर्हि किम् आदाय नियमः क्रियते इति शङ्का। किमपि अन्यदादाय नियमः कर्तव्यः एव। अन्ततो गत्वा किमपि यदि नास्ति तदा अदृष्टम् आदाय नियमः कर्तुं शक्यते। यद्यपि सः प्रश्नस्तु साङ्ख्यमतस्य उपरि तिष्ठति, सत्यमेव, तथापि अन्ततो गत्वा यदि किमपि नास्ति नियामकम् अन्यत् तर्हि अदृष्टम् आदाय नियमः इति कर्तुं शक्यते। अदृष्टम् अनुसारेणैव ज्ञानं जायते इति कुत्रचित् इदम् अदृष्टम् आदाय नियमस्तु सर्वैरपि कर्तव्यो भवति च, अत्रैव सः नियमो भवतु इत्यपि साङ्ख्याः वदेयुः। तत् तादृशेषु विषयेषु साङ्ख्याः किं वदन्ति इत्येवं बहु अस्माभिः चिन्तयितुं तेषां ग्रन्थाः न लभ्यन्ते। तस्मात् किञ्चित् कल्पनीयं तेषां रीत्या इत्येव। अदृष्टम् आदाय अन्ततो गत्वा तेषां मते व्यवस्था सम्भवति इति वक्तुं शक्यते। एवञ्च पश्यामः, एवं रीत्या साङ्ख्यानां मतं स्थितं वर्तते। तस्य ते तर्हि इदानीं पूर्वपक्षं कुर्वन्ति। तेषां पूर्वपक्षस्य निराकरणाय इदम् अधिकरणम् आरभ्यते इत्येव। पश्यामः, इदानीम् अधिकरणं प्रविश्य भाष्यं पठामि। अणवश्च इति आदौ साक्षादेव सिद्धान्तसूत्रम् अणवश्च इति। अधुना प्राणानामेव स्वभावान्तरम् अभ्युच्चिनोति। स्वभावान्तरस्य अभ्युच्चयः अयं च शब्दः प्राणानामेव, प्राणानाम् इत्युक्ते इन्द्रियाणामेव स्वभावान्तरस्य अभ्युच्चयाय इदं वर्तते। पूर्वं कश्चन अन्यः स्वभावः उक्तः। कः स्वभावः? उत्क्रमणादिकं वर्तते इत्युक्तं। यदा मरणं भवति, मरणकाले सूक्ष्मशरीरं यदा लोकान्तरं प्रति उत्क्रामति तदानीं सूक्ष्मशरीरघटकाः इमे सर्वे भवन्ति। इन्द्रियाणि सूक्ष्मशरीरस्य अन्तः वर्तन्ते। सूक्ष्मशरीरे मुख्यप्राणः वर्तते। एतत् सर्वं तत्र स्थूलशरीरे प्रनष्टे सूक्ष्मं शरीरम् इतः लोकान्तरं गच्छति इति वर्तते। तर्हि लोकान्तरगामित्वम् इति कश्चन स्वभावः पूर्वं
इन्द्रियाणां निरूपितः पूर्वस्मिन् अधिकरणे। एवम् एवम् परन्तु इदं लोकान्तरगामित्वम् उक्तं, तदनन्तरम् अयमपि अन्यस्वभावः वक्तव्यः, परिच्छिन्नत्वम् इति। तदा अस्माकं शङ्का भवति, लोकान्तरगामित्वं यदि पूर्वाधिकरणे निर्णीतं तर्हि परिच्छिन्नत्वे सत्येव किल लोकान्तरगामित्वं भवति। एवम् एकत्र विद्यमानः पदार्थः अन्यत्र गच्छति इति वक्तव्यं चेत् सः विभुः न भवेत्। एवमेवम् तर्हि लोकान्तरगामित्वादेव अन्यथानुपपत्त्या इन्द्रियाणां परिच्छिन्नत्वमपि प्राप्तमेव। पुनः किमर्थं निरूपणीयम्? पुनः किमर्थं निरूपणीयम् इत्युक्ते, सत्यं यद्यपि प्राप्तं तथापि पुनः निरूपणीयं, यतः साङ्ख्याः पृच्छन्ति किल। तर्हि साङ्ख्याः पृच्छेयुः तस्य अपरिच्छिन्नत्वं मत्वा साङ्ख्याः तत्र केवलं वृत्तिलाभः, यद्यपि शरीरं यथा आत्मा अपरिच्छिन्नः, आत्मा अपरिच्छिन्नः लोकान्तरं न गच्छति, परन्तु आत्मनः अस्मिन् लोके एकं शरीरं प्राप्नोति, तस्यैव आत्मनः लोकान्तरे शरीरं प्राप्नोति, स्थूलशरीरं प्राप्नोति इतिवत् इन्द्रियमपि न गच्छति, किन्तु अस्मिन् लोके इन्द्रियाणाम् एकेन स्थूलशरीरेण सम्बन्धो भवति, पुनः तेषामेव इन्द्रियाणां लोकान्तरे अपि व्याप्य स्थितानां लोकान्तरे पुनः शरीरान्तरं प्राप्नोति, इन्द्रियाणि शरीरान्तरं प्राप्नुवन्ति इति आत्मनः यथा निरूपणं तथैव इन्द्रियस्यापि निरूपणं कर्तव्यम् इति साङ्ख्यानां प्रश्नः एतदुपरि तिष्ठति। तस्मात् यद्यपि पूर्वाधिकरणे निरूपितं तथापि तस्य उपरि पुनः आक्षेपो जायते इति कृत्वा तस्य आक्षेपस्य निराकरणाय आक्षेपसङ्गतिः इत्युच्यते खलु। आक्षेप्य पूर्वाधिकरणसिद्धान्तं पुनराक्षिप्य, पूर्वाधिकरणसिद्धान्तः आसीत् इन्द्रियाणां लोकान्तरगतिः इति, सा लोकान्तरगतिः नैव निरूपयितुं शक्यते इन्द्रियाणाम् अपरिच्छिन्नत्वात् इति, अपरिच्छिन्नत्वात् इति मत्वा साङ्ख्याः पृच्छन्ति। तस्य मतस्य निराकरणं कृत्वा पुनः पूर्वाधिकरणे यः सिद्धान्तः सः प्रतिष्ठापनीयः इति एतदर्थम् इदम् अधिकरणम् आरभ्यते इति आक्षेपसङ्गत्या इदम् अधिकरणम् आरभ्यते। पश्यन्तु, अधुना प्राणानामेव स्वभावान्तरम् अभ्युच्चिनोति, स्वभावान्तरं परिच्छिन्नत्वम् इत्ययं स्वभावः, स्वभावान्तरं तस्य अभ्युच्चयं करोति। अणवश्च एते प्राकृताः प्राणाः प्रतिपत्तव्याः, प्राकृताः न प्रकृताः प्राणाः प्रतिपत्तव्याः। प्रकृताः प्राणाः इत्युक्ते इन्द्रियाणि इत्यर्थः। अभ्युच्चिनोति इत्यस्य कः अर्थः आचार्य? समुच्चिनोति इत्यर्थः, समुच्चयं करोति, एकीकरोति। अभ्युच्चयः समुच्चयः, योजयति इत्यर्थः। पूर्वाधिकरणसिद्धान्तेन सह इदमपि स्वभावान्तरं योजयति इत्यर्थः। आम्। अणवश्च एते प्रकृताः प्राणाः प्रतिपत्तव्याः, सूत्रार्थवर्णनम्। एते प्रकृताः प्राणाः इन्द्रियाणि अणवः प्रतिपत्तव्याः, अणवः इत्युक्ते सूक्ष्माः इत्यर्थः। अणुत्वञ्च येषां सौक्ष्म्यपरिच्छेदौ न परमाणुतुल्यत्वम्। इन्द्रियाणि स्वभावानि भवन्ति इत्युक्ते अर्थकः परमाणुतुल्यानि भवन्ति इत्यर्थो न। नैयायिकैरपि मनसः अणुत्वम् उक्तम्, अन्येषाम् इन्द्रियाणाम् अणुत्वं नोक्तम्, अन्येषाम् इन्द्रियाणाम् अणुत्वं नोक्तम्, मनसः केवलम् अणुत्वम् उक्तम्। तत्र सर्वेषाम् इन्द्रियाणाम् इदानीं परिगणनं यदा क्रियते तेषाम् अणुत्वम् इति सूत्रकारेण उक्तं, परन्तु अणुत्वम् इत्यस्य अर्थः परमाणुरूपत्वम् अथवा अणुरूपत्वम् इति न, अणुपरिमाणवत्वम् इत्यर्थो न, किन्तु सूक्ष्मत्वम् अथवा परिच्छिन्नत्वं, सूक्ष्मत्वं परिच्छिन्नत्वम् इत्याद्यर्थाः अत्र ग्राह्याः। सूक्ष्मत्वं परिच्छिन्नत्वम् अनयोः कः भेदः इत्युक्ते अनुद्भूतरूपस्पर्शादिमत्वं सूक्ष्मत्वम्, रूपस्पर्शादिकम् उद्भूतं न इत्युक्ते द्रष्टुं न शक्यते। इन्द्रियाणाम् इन्द्रियग्राह्यत्वं नास्ति, एवञ्च इन्द्रिय अग्राह्यत्वम् अत्र अणुत्वं विवक्षितम्। सूक्ष्मत्वम् इन्द्रिय अग्राह्यत्वम्, इन्द्रियग्राह्य गुणशून्यत्वम् इदम् अत्र अणुत्वम् इत्यनेन विवक्षितम्। परिच्छिन्नत्वम् इत्युक्ते परिच्छिन्नपरिमाणवत्वम् इत्येव, अविभुत्वम्,
अविभुत्वं परिच्छिन्नत्वं एवमेवम् एवम् घटादीनामपि परिच्छिन्नत्वं घटः परिच्छिन्नः इति वदामः किल इदमेव एवम् परिच्छिन्नत्वं विवक्षितम् इति हम्म परमाणुतुल्यत्वम् अत्र न विवक्षितम् इति एकः विषयः भाष्यकारैः उक्तः कुतः परमाणुरूपत्वम् उच्यताम् इन्द्रियाणां परमाणुरूपत्वस्वीकारे को दोषः अथवा अणुत्वस्वीकारे को दोषः इत्युक्ते कृत्स्नदेहव्यापि कार्य अनुत्पत्तिप्रसङ्गात् अयमेव दोषः कृत्स्न देहव्यापि नमस्कारः वाङ्गो मम नमस्कारः प्रणामः प्रणामः महेश्वरः अस्ति भवन्तः वदन्तु इदानीं स्वामी नमस्कारः अनवश्च इति सूत्रं सूत्रस्थभाष्यं वदन्नस्मि अणुत्वम् अत्र सूक्ष्मत्वं परिच्छिन्नत्वं च विवक्षितं न तु अणुपरिमाणवत्वं यदि परमाणुतुल्यत्वम् अणुपरिमाणवत्वम् इति उच्येत तर्हि कृत्स्नदेहव्यापि कार्य अनुत्पत्तिः स्यात् इति कृत्स्नदेहं व्याप्य इन्द्रियाणां कार्यं वर्तते इति अस्माकं अनुभवसिद्धम् इत्युक्ते इन्द्रियाणि यदर्थम् अनुमेयानि किमर्थम् अनुमेयानि इत्युक्ते इन्द्रियाणां कार्यं सर्वत्र शरीरे उपलभ्यते इति कृत्वा स्पर्शः त्वगिन्द्रियं सर्वशरीरव्यापि सर्वत्र शरीरे स्पर्शोपलब्धिरस्ति एवञ्च इन्द्रियाणां यदि शरीरे सर्वत्र प्रवर्तनं न स्यात् तर्हि कृत्स्नदेहव्यापि कार्यं नैव निरूपयितुं शक्येत युगपत् तदपि वक्तव्यं युगपत् कृत्स्नशरीरव्यापि कार्यं शरीरे सर्वत्र इन्द्रियाणां कार्यं जायते इति निरूपणीयम् एतन् निरूपणीयं चेत् इन्द्रियाणाम् अणुत्वं नाङ्गीकर्तव्यं यदि अणु स्यात् तर्हि एकत्रैव भूत्वा कार्यं कुर्यात् न तु सर्वशरीरे व्याप्य कार्यं न कुर्यात् तथा च गङ्गाजले निमग्नस्य सर्वशरीरव्यापि शैत्यं न उपलभ्येत त्वगिन्द्रियम् एकत्रैव वर्तते अणुः त्वगिन्द्रियस्य अणुत्वस्वीकारे शरीरे व्याप्य कार्यं करोति इति वक्तुं न शक्यते इति कृत्वा गङ्गाजले निमग्नस्य सर्वशरीरव्यापि शैत्योपलब्धिः न स्यात् एवञ्च सर्वशरीरव्यापि शैत्योपलब्धिः निरूपणीया चेत् आत्मनः अपि अणुत्वं न वक्तव्यम् इन्द्रियस्यापि त्वगिन्द्रियस्यापि अणुत्वं न वक्तव्यम् आत्मनः अणुत्वस्वीकारेपि अयमेव दोषः इति कृत्वा आत्मा अणुः इति केचन अन्ये वेदान्तिनः वदन्ति तदपि असमीचीनम् इति अनया एव युक्त्या खण्ड्यते एतत् जातम् सर्वेषाम् इन्द्रियाणां व्यापित्वं चेत् चक्षुषः अथवा श्रोत्रस्य कथं उल्लम्भः सर्वेन्द्रियशरीरव्यापित्वं त्वचः वर्तते शरीरव्यापी वर्तते इतरेषाम् इन्द्रियाणाम् अणुत्वं कथम् इतरेषाम् इन्द्रियाणां सर्वशरीरव्यापित्वमिति वा आम् सर्वशरीरे यद्यपि चक्षुरिन्द्रियं श्रोत्रेन्द्रियं वा जिह्वा वा सर्वत्र उपलभ्यते इत्युक्ते किं व्यनामकमिति मम महान् सन्तोषः महान् सन्देहः अस्ति एवं मम तथापि तेषां यद्यपि तेषां कार्यम् इन्द्रियाणां कार्यम् इत्युक्ते कृत्स्नदेहव्यापि कार्योत्पत्तिः इति त्वगिन्द्रियस्यैव व्यापित्वमपि सङ्गच्छते एवं व्यापित्वं सङ्गच्छते कृत्स्नशरीरव्यापित्वं सङ्गच्छते एवञ्च शरीरस्य मम महान् सन्तोषः प्रश्नस्तु न कृतः इदानीं क्रियते तस्मात् किमित्युक्ते इदानीं नासिकायाः घ्राणे एव उपलब्धिः वर्तते तत्रैव अस्ति उपलब्धिः घ्राणेपि त्वचः कुत्रचिदेव उपलभ्यते सर्वस्य तु नोपलभ्यते इति अणुत्वं भिन्नस्य कथम् उपपद्यते इति प्रश्नः तिष्ठति सत्यं तत् तिष्ठति
तत्र कृत्स्नशरीरव्यापिकार्यं परमाणुत्वं मास्तु मध्यमपरिमाणित्वं वा भवति इतरेषां देयेन मध्यमपरिमाणवत्वमेव समर्थनीयं मध्यमपरिमाणवत्वमेव समर्थनीयं परन्तु इदं तु अस्ति इयं तु शङ्का अस्ति एव कृत्स्नशरीरव्यापि कार्यम् इत्युक्ते तत् एकस्य त्वगिन्द्रियस्यैव उपलभ्यते अन्येषाम् इन्द्रियाणां तु न उपलभ्यते इत्येव स्थितिः वस्तुतः वर्तते परन्तु तद् त्वगिन्द्रियं अतएव शरीरे तदेव इदानीं त्वगिन्द्रियं दृष्टान्तीकृत्य अन्येषामपि अणुत्वं वारणीयम् इत्येव भाति अणुत्वं तु नेष्यते अणुत्वं यदि स्यात् केवलम् अणुतुल्यत्वं यदि स्यात् तर्हि अणुतुल्यत्वे काचन युक्तिर्वक्तव्या अणुतुल्यत्वेपि युक्तिर्नास्ति त्वगिन्द्रियस्य तु वर्तते त्वगिन्द्रियस्य तु सर्वशरीरव्यापि कार्यम् उपलभ्यते तं दृष्टान्तीकृत्य अन्यत्र साधनीयमिति भाति इति न ज्ञायते तत् आलोचनीयं मयापि न आलोचितं तदेव आलोचनीयं भवति तदालोचनीयं तत्र त्वगिन्द्रियस्य तु विषये स्पष्टं सर्वशरीर व्यापि कार्यम् उपलभ्यते अन्येषाम् इन्द्रियाणां तत्तद्गोलके एव गोलकं नियतं वर्तते इति कृत्वा तत्तद्गोलके एव स्थितिः तत्तद्गोलके स्थित्वा एकस्मिन् अवच्छेदे एव भवति अन्यत्र न भवति अन्यावच्छेदेन न भवति अन्यावच्छेदेन न भवति किन्तु सर्वसिद्धं वर्तते भवति तस्मात् प्राणस्य एकस्यैव एते प्राणाः पुनः चिन्तयामि तद्विषये अन्येषाम् इन्द्रियाणां तु त्वगिन्द्रियं दृष्टान्तीकृत्य अनुमातुं शक्यते तत्तु एकं वक्तुं शक्यते एकं यदा अन्येषाम् इन्द्रियाणाम् अणुत्वेपि परमाणुतुल्यत्वेपि किमपि प्रमाणं नास्ति परिच्छिन्नत्वे प्रमाणं वर्तते विभुत्वे प्रमाणं नास्ति तर्हि अणुत्वसाधकयुक्तिर्नास्ति इति कृत्वा एवम् उक्तम् इति भाति एकम् इत्युक्ते एकं मनसस्तु विषये वक्तुं शक्यते मनसस्तु सर्वशरीरव्यापि उपलम्भः वर्तते इति कृत्वा मनसः अपि अणुत्वं वारयितुं युक्तिरस्ति अन्येषाम् इन्द्रियाणाम् अणुत्वं वारयितुं अणुत्वे मानाभावादित्येव अन्यत् किमपि प्रमाणं नास्ति वा इति भाति अत्र श्रुतिमादाय समर्थयितुं शक्येत श्रुतिरस्ति वा तथा श्रुतिस्तु अणुत्वे श्रुतिर्नास्ति अणुत्वे श्रुतिर्नास्ति परमाणुतुल्यत्वे श्रुतिर्नास्ति तर्हि परिच्छिन्नपरिमाणत्वम् इति तावन्मात्रं सिद्ध्यति इति भाति यतः लोकान्तरगत्यन्यथानुभवत्या लोकान्तरगतिस्तु विभोः न भवति गतेरुपपादनाय परिच्छिन्नत्वं वक्तव्यं तच्च परिच्छिन्नत्वमात्रेण सिद्ध्यति अणुत्वं विशिष्य न साधयति अणुत्वमस्ति चेदेव लोकान्तरगतिः इति तु नास्ति परिच्छिन्नत्वमात्रेण लोकान्तरगतिः निरूपयितुं शक्यते एवञ्च लोकान्तरगत्य अन्यथानुभवत्यापि परिच्छिन्नत्वमेव सिद्ध्यति तत्तु अणुत्वम् एवञ्च अणुतुल्यत्वे मानं नास्ति तावदेव परन्तु कदाचित् अयम् अनुभवः अस्ति आचार्य कदाचित् अयम् अनुभवः कदाचित् उदरे शब्दः श्रूयते अस्माभिः स्वयं तर्हि सत्यं भोः उदरे श्रूयमाणोऽपि श्रोत्रेन्द्रियं कुत्र तिष्ठति इति श्रोत्रेन्द्रियं गोलके तिष्ठति श्रोत्रेन्द्रियम् उदरे गच्छति चेत् पर्याप्तं किल तावता अणुत्वं वारयितुं न शक्यते इति कदाचित् एवं वक्तुं शक्यते वा इति तदा आलोचनीयं यदि उदरेपि शब्दः श्रूयते भवदुक्तरीत्या उदरे श्रूयते तत् समकाले बहिरपि श्रूयते इति मन्यताम् मया श्रूयते उदरे शब्दः श्रूयते स तु व्यापित्वेन तत् श्रोत्रपर्यन्तम् आगच्छति स्वयं श्रोत्रेन्द्रियस्य दूरम् आगच्छति अस्माभिः श्रोत्रेन्द्रियस्य विषयदेशं गत्वा शब्दग्राहकत्वं निर्णीतं परिभाषायां तथैव उक्तं श्रोत्रेन्द्रियं विषयदेशं गत्वा शब्दग्राहकम् इति निर्णीतं तर्हि इदम् एकं सम्भाव्यते तत्र उभयत्र एककाले यदि शब्दं गृह्णाति तर्हि अणुत्वं न वक्तव्यमिति उभयत्र एककाले स्थितिर्वक्तव्या चेत् अणुत्वं न भवेत् एवं तादृशं किमपि आलोचयितुं शक्येत सम्यक् पश्यामः सूक्ष्माः एते प्राणाः स्थूलाश्चेत् स्युः मरणकाले शरीरान् निर्गच्छन्तः बिलात् अहिरिव
उपलभ्येरन् म्रियमाणस्य पार्श्वस्थैः। पश्यन्तु अत्र परिच्छिन्नपरिमाणवत्वेपि स्थूलत्वं न वक्तव्यं। स्थूलत्वं नाम चक्षुरिन्द्रियगोचरत्वं। सौक्ष्म्यं तु अवश्यं वक्तव्यं। यदि सौक्ष्म्यं न स्यात् तर्हि मरणकाले स्थूलशरीरात् निर्गच्छन्तः आगच्छन्तः एते प्राणाः इत्युक्ते इन्द्रियाणि बिलात् अहिः यदा निर्गच्छति सर्पः, यदा बिलात् निर्गच्छति सर्वेपि तं सर्पं पश्यन्ति। तद्वदेव शरीरात् निर्गच्छन्ति इमानि इन्द्रियाणि अन्यैरपि दृश्येरन् इति। तत्र तटस्थैः पार्श्वस्थैः यः म्रियमाणो वर्तते तस्य समीपे ये वर्तन्ते जनाः तैरपि अस्य इन्द्रियाणि दृश्येरन्। तस्मात् अदृश्यत्वम् अवश्यं वक्तव्यम्। इन्द्रिय अग्राह्यत्वं वक्तव्यं, तथा च सूक्ष्मत्वं वक्तव्यं। सप्तदशानाम् इन्द्रियाणां बहिर्गमनम् अस्ति। सर्वे सप्तदशापि मिलित्वा कुतः परिच्छिन्नत्वं न सम्पादयन्ति? सर्वाणि मिलित्वा गच्छन्ति। निर्गच्छन्ति। सप्तदश परमाणवः कुत्रचित् वर्तन्ते चेत् यदा बहिर्गच्छन्ति तदा दृश्येयुः इति कश्चन शङ्का वर्तते, काचन शङ्का वर्तते। न भवति आचार्याः। यतोहि तेषाम् अदृश्यत्वं स्वभावश्चेत् बहूनाम् अदृश्यानाम् एकत्रीकरणे दृश्यत्वम् आयाति इति नास्ति। येषाम् अदृश्यत्वं स्वभावः तत्र अदृश्यत्वं स्वभावश्चेत् अङ्गीकुर्मः। तदेव अणुत्वस्वीकारे, नैयायिकवद अणुत्वस्वीकारे तत्र अदृश्यत्वं स्वभावो भवति। तथा च अदृश्यत्वं स्वभावश्चेत् अणूनां बहूनाम् एकत्र स्थितौ अपि दृश्यत्वं न आयाति इत्येव नियमः। तद्वदेव एतेषामपि इन्द्रियाणां यद्यपि परमाणुतुल्यत्वं नास्ति तथापि अदृश्यत्वं स्वभावः इति वक्तव्यम्। अदृश्यत्वं स्वभावः इति कृत्वैव यतः बहूनि इन्द्रियाणि युगपत् स्थूलशरीरात् मरणकाले निर्गच्छन्ति, तदानीं युगपन्निर्गमनकाले विभवः अपि विभुर्भि सूक्ष्ममेव भवेत्। इन्द्रिय अग्राह्यं भवितुम् अर्हति। इन्द्रियाग्राह्यत्वं विभुत्वेपि सङ्गच्छते, परन्तु विभुत्वे प्रमाणं नास्ति। यदि विभुत्वं स्यात् तर्हि बहिरागमनं लोकान्तरगमनम् एतत् सर्वं न शक्यते। तस्मात् विभुत्वं त्यक्तं, परिच्छिन्नत्वं स्वीकृतं। परिच्छिन्नत्वेपि इदमपि एकमस्ति खलु तत्र युगपत् गमनम् इत्यपेक्षया अनूत्क्रमणम् इत्येव खलु तत्र उपनिषदि अस्ति। तर्हि पृष्ठतः गच्छन्ति इति किमुक्तं युगपत् गमनम् इत्यपेक्षया युगपत् गच्छन्ति इत्यपेक्षया अनूद्गच्छन्ति इति। तत्र अनूत्क्रामन्ति इति। अनूत्क्रामन्ति सत्यम्। अनुयुगपदेव प्राणमनु मुख्यप्राणस्य उत्क्रमणमनु अन्यानि सर्वाणि इन्द्रियाणि गच्छन्ति इत्येव। तर्हि मुख्यप्राणः इत्युक्ते अस्माकं श्वासोच्छ्वासः क्रियते खलु, सः मुख्यप्राणः उच्छ्वासवायुः, तस्य उत्क्रमणम् अनु अन्यानि सर्वाणि इन्द्रियाणि उद्गच्छन्ति इत्युक्ते तद् युगपदेव। तर्हि युगपद् उत्क्रमणम् अस्ति। युगपद् उत्क्रमणकाले अपि ते यदि स्थूलाः स्युः तर्हि अन्यैरपि दृश्येरन् न तु दृश्यन्ते इति कृत्वा स्थूलत्वं न वक्तव्यं, परिच्छिन्नत्वं च वक्तव्यं, स्थूलत्वं न वक्तव्यम्। एवञ्च किं जातं? विभुत्वं नास्ति, परमाणुतुल्यत्वं च नास्ति, सूक्ष्मत्वं वर्तते, स्थूलत्वं नास्ति। घटादिवत् स्थूलत्वं नास्ति, परिच्छिन्नत्वसत्त्वेपि घटादिवत् स्थूलत्वं नास्ति, विभुत्वं च नास्ति, परमाणुवत् अणुत्वं नास्ति, सूक्ष्मत्वं वर्तते। एवं रीत्या इन्द्रियाणां स्वरूपं निरूपितमस्ति। सर्वाणि इन्द्रियाणि इन्द्रिय अग्राह्यानि इत्येव सिद्धान्तः। एवमेवमेवं सर्वाणि इन्द्रियाणि इन्द्रिय अग्राह्यान्येव। इन्द्रिय अग्राह्यत्वाभिप्रायेण सूक्ष्म अणुः इति शब्दः प्रयुक्तः इति सूत्रकारैः। अणवच्च इति इन्द्रिय अग्राह्यत्वाभिप्रायेण सः शब्दः प्रयुक्तः इति जातम्। परिच्छिन्नाश्च एते प्राणाः परिच्छिन्नाश्च एते प्राणाः सर्वगताश्चेत् स्युः उत्क्रान्तिगत्यागतिश्रुतिव्याकोपः स्यात् इति। यदि सर्वगताः इमे स्युः तर्हि उत्क्रान्तिः गतिः आगतिः इत्येतत् सर्वं नैव निरूपयितुं शक्यते इति कृत्वा तत्प्रतिपादकानां श्रुतिवाक्यानां अर्थः बाधितः स्यात् इति श्रुतिव्याकोपः स्यात्। तद्गुणसारत्वं च जीवस्य न सिद्ध्येत् इति। तद्गुणसारत्वं जीवस्य
तद्गुणसारत्वाच्च तद्व्यपदेशः इत्युक्तम्। अन्यत्र सूत्रे जीवस्य अणुत्वव्यपदेशः कुत्रचित् कृतः। तत् कथं जीवस्तु विभुः खलु, जीवस्य स्वरूपेण विभुत्वं वर्तते, कथं जीवस्य अणुत्वव्यपदेशः श्रुत्या क्रियते इत्युक्ते तद्गुणसारत्वात् तद्व्यपदेशः इति सूत्रकारेण परिहारः कृतः। तत्र तद्गुणसारत्वं नाम इन्द्रियगुणसारत्वम् इत्युक्ते इन्द्रियगुणम् आदाय जीवस्यापि अणुत्वव्यपदेशः क्रियते इत्येव। इन्द्रियोपाधिकत्वात् जीवस्य अनेके उपाधयः सन्ति, तत्र इन्द्रियमपि उपाधि, इन्द्रियम् उपाधिम्, इन्द्रियं वा मनो वा उपाधित्वेन अभ्युपगम्य जीवस्य अणुत्वव्यपदेशः श्रुत्या क्रियते इत्युक्तम्। यदि इन्द्रियाणामपि विभुत्वं स्यात् तर्हि इन्द्रियाण्यादाय जीवस्य अणुत्वव्यपदेशः कथं कर्तुं शक्येत? नैव कर्तुं शक्येत। अतः इन्द्रियोपाधिकः जीवस्य अणुत्वव्यपदेशः यदि उपपादनीयः स्यात् तर्हि उपाधेः अणुत्वं प्रथमतः निरूपणीयम्। उपाधेरपि विभुत्वं यदि स्यात् तर्हि जीवस्य तदादाय अणुत्वव्यपदेशः कर्तुं न शक्येत इति कृत्वा तद्गुणसारत्वं न स्यात्, तद्गुणसारत्वं जीवस्य न सिद्ध्येत्। तस्मात् जीवस्य इन्द्रियगुण औपाधिकम् अणुत्वं यदि निरूपणीयं तर्हि इन्द्रियाणां प्रथमतः अणुत्वं निरूपणीयम्। अणुत्वं नाम सूक्ष्मत्वं निरूपणीयं, परिच्छिन्नत्वं निरूपणीयम्। अतः सर्वगतत्वं नाङ्गीकर्तव्यम् इति। सर्वगतानामपि वृत्तिलाभः शरीरदेशे स्यादिति चेत् इदमेव इदानीं साङ्ख्यानां मतम्। अत्र साङ्ख्याः पूर्वपक्षिणः इत्युक्तं, पूर्वपक्षिणाम् आशयः भाष्यकारैः नैव विवृतः खलु इत्युक्ते यद्यपि सिद्धान्तनिरूपणात् पूर्वं न विवृतः, परन्तु सिद्धान्तम् उक्त्वा अनन्तरं पूर्वपक्षिणां मतम् आनीय खण्ड्यते। किं तत् पूर्वपक्षिणां मतम् इत्युक्ते सर्वगतानामपि इन्द्रियाणि सर्वगतानामपि इन्द्रियाणां वृत्तिलाभः शरीरदेशे इति। वृत्तिलाभः इत्युक्ते कार्यकारित्वम् इत्यर्थः। वृत्तिलाभो नाम कार्यकारित्वम्। इन्द्रियाणि यद्यपि सर्वव्यापीनि भवन्ति, अपरिच्छिन्नानि भवन्ति, अहङ्कारकार्याणि भवन्ति, तथापि तेषां कार्यकारित्वं तु शरीरदेशे एव भवति इति कृत्वा शरीरात् बहिः इन्द्रियाणां कार्योपलब्धिः स्यात् इत्यादिकं वक्तुं न शक्यते। इन्द्रियाणां कार्यकारित्वं तु शरीरदेशे एव इति निरूपयितुं शक्यते। तथा च न कोऽपि दोषः इति चेत् न वृत्तिमात्रस्य करणत्वोपपत्ते इति खण्डनं। किं खण्डितम् इदानीं? वृत्तिमात्रस्य करणत्वोपपत्ते इति अयमाशयः भाष्यस्य। यदि वृत्तिलाभः शरीरे इत्युच्यते तर्हि वृत्तिरेव करणम् इति स्यात्। इन्द्रियवृत्तिस्तु शरीरे भवति। इन्द्रियाणां का इन्द्रियवृत्तिः, इन्द्रियवृत्तिर्नाम इन्द्रियद्वारा जायमाना या वृत्तिः सा शरीरमादाय एव भवति इति। एवं यदि परिहारः क्रियते तर्हि इदानीं चक्षुरिन्द्रियं भवता किमुक्तं स्यात्? चक्षुरिन्द्रियम् इति यदस्ति तत् सर्वव्यापि भवति, तथापि चक्षुरिन्द्रियजन्या वृत्तयस्तु शरीरावच्छेदेनैव भवन्ति इति कृत्वा कोऽपि दोषो नास्ति इति भवता उच्यते। तर्हि इदानीं वृत्तिरेव इन्द्रियम् इति भविष्यति। एवं यदि उच्यते यत् तत्र कार्यं करोति, नाम रूपदर्शनाय यत् करणत्वेन करणभूतं भवति, रूपदर्शनाय कार्यकारी यः पदार्थः सः खलु इन्द्रियं। रूपदर्शनं करणं विना न भवति इति कृत्वा चक्षुरिन्द्रियं कल्प्यते। रूपदर्शनं नाम क्रिया, या काचन क्रिया करणं विना न भवति, तदर्थं किञ्चित् करणं कल्पनीयं, तदेव करणम् इन्द्रियम् इति यदा उच्यते तर्हि रूपदर्शनाख्यं यत् कार्यं तादृशस्य कार्यस्य निष्पत्त्यर्थं व्यापारवान् यः पदार्थः सः इन्द्रियम् इति वक्तव्यम्। इदानीम् इन्द्रियं तु सर्वत्र व्याप्य विद्यमानः पदार्थः, तस्य कार्यकारित्वं वृत्तिलाभः शरीरदेशे इति उच्यते चेत् तत्र सा वृत्तिः या वर्तते सा वृत्तिरेव इन्द्रियम् इति भविष्यति। यतः दर्शनरूपकार्यं वृत्तेरेव इदानीं, यतः वृत्तिरेव शरीरदेशे स्थित्वा दर्शनरूपं कार्यं जनयति।
तर्हि तद् वृत्तिरेव इन्द्रियम् इति भविष्यति, न तु इन्द्रियान्तरं तदपेक्षया अन्यत् इन्द्रियमेव न सिद्ध्येत् इति। एवम्। अतः वृत्तिमात्रस्य करणत्वं स्यात् इत्यर्थः, करणत्वोपपत्तेः इति। वृत्तिमात्रस्य करणत्वोपपत्त्या वृत्त्यपेक्षया अतिरिक्तस्य इन्द्रियस्य सिद्धिरेव न स्यात् इत्यर्थः। वृत्तिमात्रस्य करणत्वं सिद्ध्येत्, न तु तदपेक्षया अन्यस्य इन्द्रियस्य सिद्धिः। यदेव ह्युपलब्धिसाधनं वृत्तिः अन्यद्वा तस्यैव नः करणत्वं संज्ञामात्रे विवादः इति करणानां व्यापित्वकल्पना निरर्थिका इति स्वयमेव भाष्यकारः अर्थं विवृणोति। पश्यन्तु, यदेव हि उपलब्धिसाधनम्, उपलब्धिः रूपोपलब्धिं प्रति यत् साधनं तत् चक्षुः इति वक्तव्यम्। यदि रूपोपलब्धिं प्रति, रूपोपलब्धिर् नाम नियतरूपोपलब्धिः, नियता या रूपोपलब्धिः, तां रूपोपलब्धिं प्रति यत् साधनं तदिदानीं चक्षुरिन्द्रियमिति वक्तुं न शक्यते। कुतः? चक्षुरिन्द्रियं सर्वत्र व्याप्य तिष्ठति भवन्मते इति कृत्वा नियतां रूपोपलब्धिं प्रति नैव उपयुज्यते इति स्थिते, नियतां रूपोपलब्धिं प्रति यदुपयुज्यते वृत्तिर्वा अन्यद्वा यत्किमपि भवतु तस्यैव इन्द्रियत्वं स्यात्। तदेव चक्षुरिन्द्रियं, तदेव करणं, रूपोपलब्धिं प्रति करणं चक्षुरिन्द्रियम् इति स्यात्। संज्ञामात्रे विवादः। भवता तु वृत्तिः इत्युच्यते, मया तु चक्षुरिन्द्रियम् इत्युच्यते, तावन्मात्रं विवादः इति स्यात् इति कृत्वा भवन्मते चक्षुरिन्द्रियम् इति पदार्थ एव अन्यः न सिद्ध्येत् इति कृत्वा करणानां व्यापित्वकल्पना निरर्थिका। इन्द्रियाणां सर्वव्यापकत्वम् इति पक्षः अयुक्तः एव। तस्य तथा कल्पनस्य किमपि प्रयोजनं नास्ति। यतः इन्द्रियाणां सर्वव्यापित्वं प्रकल्प्यापि नियमेन रूपोपलब्ध्यर्थं कश्चित् परिच्छिन्नपदार्थः अन्यः अङ्गीकर्तव्यः इति आपतितं। किं तत्? वृत्तिः। तर्हि परिच्छिन्नं कञ्चन अन्यं पदार्थम् अनङ्गीकृत्य भवता व्यवस्था कर्तुं न शक्यते। तर्हि यः परिच्छिन्नः पदार्थः व्यवस्थाकल्पनाय अङ्गीकर्तव्यो भवति, तस्य परिच्छिन्नपदार्थस्यैव इन्द्रियत्वं कल्पनीयं स्यात्, न तु तदपेक्षया अन्यस्य इति स्थिते सर्वव्यापि किञ्चित् इन्द्रियं प्रकल्प्य किमपि प्रयोजनं तव नास्ति इति कृत्वा व्यापित्वकल्पना निरर्थिका। तस्मात् सूक्ष्माः परिच्छिन्नाश्च। आचार्य, अत्र तस्यैव नः करणत्वम् इत्यस्ति खलु? नः इत्यस्य कः अर्थः? अस्माकम् इत्यर्थो वा? अस्माकमिति, अस्माकम् इत्यर्थः। यदेव हि उपलब्धिसाधनं वृत्तिः अन्यद्वा त्वया कल्प्यते तस्यैव नः अस्माकं मते करणत्वं, तदेव अस्माभिः करणत्वेन स्वीक्रियते इति वक्तव्यं। केवलं संज्ञामात्रे विवादः। त्वया तु वृत्तिः इति संज्ञा दीयते, मया इन्द्रियमिति संज्ञा दीयते, तावन्मात्रम् आवयोर्विवादः इति स्यात्। तस्मात् सूक्ष्माः परिच्छिन्नाश्च प्राणाः इति अध्यवस्यामः, निश्चयं कुर्मः। अध्यवस्यामः इत्युक्ते निश्चयं कुर्मः इति अर्थः। अग्रिमम् अधिकरणं श्रेष्ठश्च इति। श्रेष्ठश्च मुख्यश्च प्राणः इतरप्राणवत् ब्रह्मविकारः इत्यतिदिशति इति। मुख्यप्राणः इत्युक्ते इन्द्रियाणि न, श्वासोच्छ्वास रूप वृत्तिविशिष्टः यः पदार्थः सः मुख्यप्राणः। सोऽपि सः उत्पद्यते वा इत्युक्ते सोऽपि इतरप्राणवत् ब्रह्मविकार एव इति अतिदिशति। पूर्वोक्तन्यायम् अत्रापि अधिदेशेन प्रापयति। सोऽपि ब्रह्मणः विकार एव। किमर्थं शङ्का तत्र? अतिदेशः किमर्थं कर्तव्यः इत्युक्ते तत्र काचन शङ्का भवति इति। श्रुतिवशादेव शङ्का भवति। तच्च अविशेषेणैव सर्वप्राणानां ब्रह्मविकारत्वम् आख्यातम्। एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च इति। सेन्द्रियमनोव्यतिरेकेण प्राणस्य उत्पत्तिश्रवणात् इति। सेन्द्रियमनोव्यतिरेकेण प्राणस्य उत्पत्तिश्रवणात् स प्राणमसृजत इत्यादि श्रवणेभ्यश्च। किमर्थः पुनः अतिदेशः इति पश्यन्तु। पूर्वमेव उक्तं सर्वाणि इन्द्रियाणि उत्पद्यन्ते, ब्रह्मणसकाशात् उत्पद्यन्ते, प्राणाः उत्पद्यन्ते, सर्वम् उक्तम्। एतस्मात् जायते प्राणः मनः सर्वेन्द्रियाणि च इति श्रुतिरस्ति। एतस्मात् जायते प्राणः, प्राणः इत्यनेन मुख्यप्राणः उच्यते। मनः सर्वेन्द्रियाणि च एतस्मादेव जायन्ते इत्युक्तम्।
यावद्विकारं तु विभागो भवति इत्यत्रे विधं संगति न्यायश्च वर्तते यावत् विकारं तु विभागो लोकवत् इति न्यायश्च वर्तते जनेन विधं सिद्धम् एवमेवं ब्रह्मापेक्षया यत्किञ्चित् जन्यत्वेन प्रसिद्धं जन्यन्ते तत्सर्वं ब्रह्मणः सकाशादेव साक्षात् परम्परया वा जायते इति वक्तव्यं यत्किञ्चित् ब्रह्म व्यतिरिक्तं जन्यत्वेन प्रसिद्धं तद् वक्तव्यम् अन्यथा मायायाः अपि उत्पत्तिः वक्तव्या इति स्यात् तद् नास्ति तद् जन्यत्वेन जनकम् अप्रसिद्धमिति कृत्वा मायायाः उत्पत्तिर्न वक्तव्या यत्किञ्चित् यस्य कस्यापि जन्यत्वे प्रमाणमस्ति तत्सर्वं साक्षात् परम्परया वा ब्रह्मणः सकाशादेव जायते इति न्यायः सोऽपि न्यायः ब्रह्मव्यतिरेकेण अभावात् इत्यर्थः वस्तुतः एवमेवमेवमेवमेवं ब्रह्मव्यतिरेकेण अभावात् अन्यथा प्रतिज्ञा एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उपपादयितुं न शक्येत इति एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च इति सेन्द्रियमनोव्यतिरेकेण प्राणस्य उत्पत्तिश्रवणात् मनः इन्द्रियाणि तद्व्यतिरेकेण विशिष्य प्राणः उत्पद्यते एतस्मात् जायते प्राणः इति विशिष्य उक्तम् सेन्द्रियमनोव्यतिरेकेण प्राणस्य उत्पत्तिश्रवणात् स प्राणमसृजत इत्यादि श्रवणेभ्यश्च स प्राणमसृजत इति प्रश्नोपनिषदि प्राणस्य उत्पत्तिः विशिष्य उक्ता वर्तते तर्हि सर्वत्र ब्रह्मणः सकाशात् प्राणस्य उत्पत्तिः उक्ता एव अस्ति इति कृत्वा मुख्यप्राणस्य उत्पत्तिः अस्ति न वा इति किमर्थं शङ्का कार्या किमर्थं पुनरतिदेशः पूर्वाधिकरणन्यायस्य अतिदेशः कर्तव्यः इति विशिष्य किमर्थं वक्तव्यम् अतिदेशस्तु स्वयमेव भवति मम ध्वनिः पुनः श्रूयते इति इदानीं प्रतिध्वनिरूपेण श्रूयते पश्यामः किञ्चित् अत्र पश्यामः अधिक आशङ्कापाकरणार्थः भवन्तः म्यूट् कुर्वन्तु कदाचित् तदर्थं स्यात् तद्वशात् स्यात् मम यदा प्रष्टव्यं तदा पृच्छन्तु इति इदानीं सम्यक् जातम् अन्यथा मम शब्दः पुनः श्रूयमाणः आसीत् किमर्थं पुनरतिदेशः उच्यते अधिकाशङ्कापाकरणार्थः काचन अधिकाशङ्का अत्र जायते इति कुतः इत्युक्ते नासदीयसूक्ते नासदीये हि ब्रह्मप्रधाने सूक्ते ब्रह्मप्रधानं सूक्तमिदं ब्रह्मपरं सूक्तम् इदं नासदीयसूक्तं ऋग्वेदे वर्तते तत्र मन्त्रवर्णो भवति न मृत्युरासीत् अमृतं न तर्हि न रात्र्या अह्नः आसीत् प्रकेतः आनीदवातं स्वधया तदेकं तस्मात् न किञ्चिन्नाम इति अत्र आनीत् इति अस्ति पदं तदेव अस्माकम् अपेक्षते सृष्टेः पूर्वं न मृत्युरासीत् अमृतं न तर्हि न रात्र्या अह्नः आसीत् प्रकेतः तत्र नासीत् इत्युक्त्वा अत्र आनीत् इत्येकं पदं वर्तते आनीत् इति प्राणकर्मोपादानात् इति अस्ति आनीत् इति अनिति चेष्टते इत्यर्थः तर्हि चेष्टावत् किञ्चित् आसीत् इति चेष्टां सूचयति आनीत् इति प्राणकर्मोपादानात् प्राणस्य अयम् इदं कर्म इति कृत्वा आनीत् इति धातुना प्राणस्य कर्म उपस्थाप्यते तस्मात् आनीत् इति प्राणकर्मोपादानात् प्रागुत्पत्तेः सन्तमिव प्राणं सूचयति उत्पत्तेः प्रागपि महाभूतानां सृष्टेः प्रागपि प्राणः आसीत् इति सूचना लभ्यते तस्मात् अजः प्राणः प्राणस्य उत्पत्तिर्नास्ति उत्पत्तेः प्रागेव विद्यमानत्वात् इति हेतु प्राणः नोत्पद्यते उत्पत्तेः प्रागेव विद्यमानत्वात् तस्मात् अजः प्राणः अजः जन्मशून्यः प्राणः इति जायते कस्यचिन् मति एवं काचन शङ्का संभाव्यते तदर्थं तस्मात् अतिदेशेन अपनुदति ताम् अतिदेशेन अपनुदति तां शङ्काम् अतिदेशेन न्यायातिदेशेन अपनुदति वारयति कथम् आनीत् शब्दो अत्र सूत्रं श्रेष्ठश्च इति श्रेष्ठशब्देन अत्र मुख्यप्राणः उच्यते सः ज्येष्ठत्वात् श्रेष्ठः इति अत्र आनीत् शब्दोऽपि आनीत् शब्दश्रवणात्
इयं शङ्का उत्पन्ना किल तर्हि तत्र शङ्कावारणाय आनीत् शब्दस्य गतिं कल्पयति। आनीत् शब्दोऽपि न प्रागुत्पत्तेः प्राणसद्भावं सूचयति इति। यद्यपि तत्र मन्त्रे आनीत् शब्दः वर्तते परन्तु तावता प्राणस्य सृष्टेः पूर्वम् अनचेष्टायाम् इति प्राणः प्राण उत्पत्तेः पूर्वमपि आसीत् इति शङ्का जायते। तदेव अनीति अनिति चेष्टते तस्य अनचेष्टायामिति समाधानं। धात्वर्थम् आलोचयतः एवं शङ्का जायते इत्येव पूर्वपक्षः उक्तः। तर्हि एवं न भवति। आनीत् शब्दोऽपि न प्रागुत्पत्तेः प्राणसद्भावं सूचयति। अवातम् इति विशेषणात् इति। आनीत् अवातम् इत्यस्ति। इदानीम् अवातम् आनीत् इत्युक्ते वातं विनैव आनीत् इति अर्थः प्रतीयते। इत्युक्ते इदं यथाश्रुतं नैव सङ्गच्छते। अत्र कश्चित् गौणार्थो वक्तव्य एव। तत्र यथा ईशावास्ये अनेजदेकम् अनेजत् जवीयः इत्युच्यते। तत्र गमनं विनैव देशान्तरं प्राप्नोति इतिवत् विपरीतम् उच्यते। तद्वदेव अत्रापि अवात् अवातम् आनीत् अवातम् आनीत् अवातम् अवातम् आनीत् इत्यस्ति। तर्हि वातक्रियां विनैव चलनक्रिया करोत् इति एवम् अर्थः प्रतीयते। तर्हि वातक्रिया नास्ति, प्राणस्य क्रिया नास्ति। सामान्यतः प्राणस्य क्रियां विना चलनं लोके न भवति इति स्थिते अत्र तु सृष्टेः प्राक् प्राणस्य क्रियां विनैव चलनमभूत् इति कथनस्य चलनमभूत् इत्यत्र तात्पर्यं नास्ति, किन्तु किञ्चित् सद्रूपं तत्र आसीत् इत्यत्रैव तात्पर्यम् इति। ब्रह्मणः जगदुत्पत्तेः प्रागपि ब्रह्मणः सत्त्वप्रतिपादने एव तात्पर्यम् इत्येवं रूपेण आनीयते। अवातमिति विशेषणात् एवमेव अवादमिति विशेषणात् अप्राणो ह्यमनः शुभ्रः इति च मूलप्रकृतेः प्राणादि समस्तविशेषरहितत्वस्य दर्शितत्वात्। मूलप्रकृतेः अप्राणो ह्यमनः शुभ्रः इत्यादि श्रुत्या समस्तविशेषरहिततादशायामेव मूलप्रकृतिः इति व्यवहारः दर्शितत्वात्। तस्मात् कारणसद्भावप्रदर्शनार्थ एव अयम् आनीत् शब्दः इति। जगतः कारणं किञ्चित् सूक्ष्मरूपेण आसीदेव इति प्रदर्शनार्थम्। अत्यन्तं शून्यवादः शून्यमेव शून्यत्वं वारयितुम् अत्यन्तं शून्यमेव इति सृष्टेः पूर्वं शून्यतैव इत्येवं शङ्का मा भूत् इत्येतदर्थं कारणीभूतस्य पदार्थस्य सद्भावप्रदर्शनाय आनीत् इत्युक्तम्। न तु प्राणनक्रियाविशिष्टं किञ्चित् आसीत् इत्यत्र तात्पर्यं नास्ति। तस्मात् प्राणो वर्तते इति एतावन्मात्रेण मन्त्रवर्णमात्रेण अस्माभिः कल्पयितुं न शक्यते इति तात्पर्यम्। प्राणादि समस्तविशेषरहितत्वस्य दर्शितत्वात्। तस्मात् कारणसद्भावप्रदर्शनार्थ एव अयम् आनीत् शब्दः इति। श्रेष्ठ इति च मुख्यप्राणम् अभिदधाति। श्रेष्ठशब्दः अत्र मुख्यप्राणस्य मुख्यप्राणः इत्यर्थे प्रयुक्तः वर्तते। प्राणो वावत् ज्येष्ठश्च श्रेष्ठश्च इति श्रुतिनिर्देशः। श्रुतौ प्राणः श्रेष्ठशब्देन ज्येष्ठशब्देनश्च निर्दिष्टो वर्तते इति कृत्वा तमेव श्रौतं शब्दमादाय सूत्रकारः सूत्रं कृतवान्। श्रेष्ठश्च ज्येष्ठः इति वयसा, श्रेष्ठः इति गुणेन श्रेष्ठः। सत्यं सत्यं। गुणेन गुणेन श्रेष्ठः, वयसा ज्येष्ठः। वयसा जायस्तमपि प्रेत्य ज्येष्ठः इत्युच्यते। तदपि अत्र उपपादनं कृतं। ज्येष्ठत्वं कथमिति भाष्यकारैरुच्यते। ज्येष्ठश्च प्राणः शुक्रनिषेककालादारभ्य तस्य वृत्तिलाभात् इति। तत्र प्राणनक्रिया तु शुक्रनिषेककालादारभ्य यदा शुक्रशोणिकसंयोगेन शरीरमिव किञ्चित् जायते तदा आरभ्य प्राणनक्रिया वर्तते। इन्द्रियाणां तु व्यापारस्तु पश्चादेव भवति, तस्मिन् काले न भवति इति कृत्वा इन्द्रियव्यापारः यदा आरभ्यते ततः पूर्वमेव प्राणिनां प्राणनव्यापारः आरभ्यते इति कृत्वा प्राणव्यापारः यदा आरभ्यते ततः परं जन्म इत्यपि व्यवहारो वर्तते। आद्य प्राणसंयोगः जन्म इत्येवं जन्मनः लक्षणं वदन्ति तार्किकाः अपि।
प्राण प्राणस्य प्राणेन सह आद्यसंयोगः जन्म शरीरस्य शरीरप्राणसंयोगः आद्यशरीरप्राणसंयोगो जन्म इति जन्मलक्षणं भवति। जलबिन्दवः प्राणश्चेत् पूर्वमेव तस्य चेष्टा कथं नास्ति? किम् आचार्यः जलबिन्दवः जलबिन्दवः एव प्राणाः भवन्ति। अनन्तरं प्राणः अनन्तरम् आगच्छति चेत् जीवरहितस्य तस्य कथं वा सृष्टिः सद्भावः कथं? जलबिन्दवः इति कुत्र उच्यते? अणूनां समवायेन तस्य प्राणः उत्पद्यते। पश्चात् उत्पद्यते इत्येव। पञ्चमहाभूतानां सृष्टि अनन्तरं पञ्चीकरणात् प्राक् प्राणानाम् उत्पत्तिः, पञ्चप्राणानाम् उत्पत्तिः इत्येव क्रमः। पञ्चीकरणानन्तरं पञ्चभिः प्राणैः पाञ्चभौतिकाः पञ्चभिः भूतैः प्राणाः उत्पद्यन्ते। तत्र वायोः विशेषः अधिकः इति कृत्वा वायुविशेषः अयम् इत्यपि व्यवहारो भवति। पञ्चीकरणात् प्रागेव, पञ्चीकरणात् प्राग् इति वक्तव्यम्। अपञ्चीकृतैर्भूतैः प्राणानाम् उत्पत्तिः। तत्र ज्येष्ठश्च प्राणः शुक्रनिषेककालात् आरभ्य तस्य वृत्तिलाभात्, न चेत् तस्य तदानीं वृत्तिलाभः स्यात्। योनौ निषिक्तं शुक्रं पूयेत न सम्भवेद्वा श्रोत्रादीनां तु कर्णषष्कुल्यादिस्थानविभागनिष्पत्तौ वृत्तिलाभात् न ज्येष्ठत्वम् इति। यदि इदानीं तत्र शुक्रशोणितकाले एव तत्र प्राणस्य वृत्तिर्न स्यात् तर्हि शुक्रं पूयेत इति, नश्येत् इति, तस्य शरीररूपेण विकासो न स्यात्, परिणामो न स्यात्। तस्मात् शुक्रशोणितसंयोगकाले एव प्राणस्य वृत्तिलाभो वर्तते इति। श्रोत्रादीनाम् इन्द्रियाणां तु तदानीं वृत्तिलाभो नास्ति। किमर्थं नास्ति इत्युक्ते तेषां गोलकम् अपेक्षते। गोलकम् आदाय एव तेषां वृत्तिलाभः वक्तव्यः। गोलकं तु कर्णषष्कुल्यादि, तेषां तु निष्पत्ति अनन्तरमेव श्रोत्रादीनां वृत्तिलाभो भवति। यद्यपि श्रोत्रादीनां प्रवेशस्तु अस्ति, सूक्ष्मशरीरप्रवेशकाले एव श्रोत्रादीनामपि प्रवेशो जातः इति वक्तव्यम्। अन्यथा तत्र सूक्ष्मशरीरं प्रविष्टम् इन्द्रियाणि न प्रविष्टानि इति तु वक्तुं न शक्यते। यतः इन्द्रियादीनामपि सूक्ष्मशरीरघटकत्वात्। एवञ्च सूक्ष्मशरीरं प्रविष्टम् इत्यस्य इन्द्रियाण्यपि प्रविष्टानि इत्येव अर्थः। परन्तु तेषां कार्यकारित्वं नास्ति। कार्यकारित्वं तु कदा इत्युक्ते गोलकनिष्पत्ति अनन्तरमेव इति कृत्वा कर्णषष्कुल्यादि षष्कुल्यानिर्माण अनन्तरमेव इति कृत्वा तेषां कार्यकारित्वं पश्चात् वर्तते। यद्यपि प्रवेशस्तु युगपदेव, प्राणस्य यदा प्रवेशः तदा एव इन्द्रियाणामपि प्रवेशो वक्तव्यः। तत्कृतं ज्येष्ठत्वं वक्तुं न शक्यते युगपत् प्रविष्टत्वात्। परन्तु कार्यकारित्वं तु पश्चात् इति कृत्वा तावन्मात्रम् आदाय तत्र प्राणस्य मुख्यप्राणस्य इन्द्रियाणाम् अपेक्षया ज्येष्ठत्वव्यवहारः श्रुत्युक्तः व्यवहारः उपपादनीयः इति भाष्यकारैः स्पष्टीकृतम्। श्रोत्रादीनां तु कर्णषष्कुल्यादिस्थानविभागनिष्पत्तौ वृत्तिलाभात् न ज्येष्ठत्वम्। श्रेष्ठश्च प्राणो गुणाधिक्यात्, तदेव आचार्यैः उक्तम्। श्रेष्ठश्च प्राणः कुतः? गुणाधिक्यात्। केन गुणेन अयम् अधिकः इत्युक्ते न वै शक्ष्यामस्त्वदृते जीवितुम् इति श्रुतेः। त्वदृते वयं जीवितुं न शक्ष्यामः इति। प्राणव्यापारं विना अस्माकं जीवनमेव न भवति। इन्द्रियव्यापारं विनापि सुषुप्तिदशायां स्वप्नावस्थायां च जीवनं भवति। प्राणव्यापारं विना मुख्यप्राणस्य व्यापारः यदा स्थगितो भवति तावता मरणं जायते इति कृत्वा जीवनान्तरीयकमिदं। मुख्यप्राणस्य व्यापारः जीवनान्तरीयकः। यदा यदा जीवनं तदा जीवनमिति व्यवहारः एव मुख्यप्राणव्यापारम् आदाय अस्माभिः क्रियते। मुख्यप्राणस्य व्यापारो नष्टश्चेत् जीवनं समाप्तम् इत्येव निर्णयः क्रियते इति कृत्वा तत्र मुख्यप्राणम् आदाय जीवितुमेव न शक्यते इति कृत्वा अस्य अनेन गुणेन जीवनदायकत्वेन रूपेण अस्य श्रेष्ठत्वं वर्तते। इदं तु इन्द्रियाणां नास्ति इति कृत्वा इन्द्रियाणाम् अपेक्षया अयं श्रेष्ठः इत्यपि श्रुत्या उक्तम् इति। इदं सर्वम् अधिकरणनिरूपणस्य घटकं न, शेषविचारः प्रसङ्गादिदं सर्वम् उक्तम् इत्येव। अधिकरणं तु किमर्थं नाम तत्र उत्पत्तिप्रतिपादनाय एव। श्रेष्ठश्च उत्पद्यते इत्येव सूत्रार्थः। तत्प्रसङ्गात् श्रुत्यर्थोऽपि भाष्यकारैः
निवृतः इति कशब्देन तदपि सूच्यते इति वा वक्तुं शक्यते इति एतावन्मात्रम् अधिकरणद्वयम् इदानीं निरूपितमिति सर्वान् प्रणम्य विशिष्य आचार्यपादाः अत्र उपविष्टाः अस्माकम् अनुग्रहाय उपविष्टाः तानपि तत्र स्वयं प्रणम्य भवतां समयनेन महान् सन्तोषः जातः। धन्यवादाः। अवश्यम् अवश्यम् एवमेव प्रतिहायनं भवद्भिः आगत्य चालनीयम्। आगत्य चालनं वा अत्र स्थित्वा चालनं वा उभयं भविष्यति। उभयमपि सम्भवं। तद्दूरे तद् उ अन्तिके इति श्रुतेः। तद्वन्तिके। नमस्कारः। नमस्कारः। श्रीगुरुभ्यो नमः।